गायत्र्यै नमः। नमः पुष्पं शमय। ॐ ऐं ह्रीं श्रीं व्याहृत्यै नमः। ॐ ऐं ह्रीं श्रीं सत्यायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं द्विजवन्दनिषेवितायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं तत्त्वासनायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं तत्त्वमय्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं पञ्चभूषान्तरस्थितायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं निस्सीममहिम्ने नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं नित्ययौवनायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं मदशालिन्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं मदपूर्णितरक्ताक्षै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं मदपाटलखण्डभुवे नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं चन्दनद्रवदिग्धाङ्ग्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं चाम्पेयकुसुमप्रियायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कुशलायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कोमलाकाराय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कुलकुल्लायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कुलेश्वर्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कुलकुण्डालयायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं पौरमार्गतत्परसेवितायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कुमारगणनाथाम्बायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं तुष्ट्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं पुष्ट्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं मत्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं नृत्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं शान्त्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं स्वस्तिमत्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कान्त्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं नन्दिन्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं विघ्ननाशिन्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं तेजोवत्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं त्रिनयनायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं लोलाक्षै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कामरूपिण्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं मालिन्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं हंसिन्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं मात्रे नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं मलयाचलवासिन्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं सुमुख्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं नलिन्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं सुभ्रुवै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं शोभनायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं सुरनायिकायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं आदकण्ठ्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कान्तिमत्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं शोभिन्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं सूक्ष्मरूपिण्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं वज्रेश्वर्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं वामदेव्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं वयोवस्तानिवर्जितायै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं सिद्धेश्वर्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं सिद्धविद्यायै नमः। सिद्धमात्रे नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं यशस्विन्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं युद्धनिलयाय नमः। पुष्पं समर्पयामि। ऐं ह्रीं श्रीं आनन्दवर्णाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं त्रिलोचनाय नमः। पुष्पं समर्पयामि। ऐं ह्रीं श्रीं खड्वाङ्गादिप्रहरणाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं पदनैकसमन्विताय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं पायसान्नप्रियाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं तपस्साय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं पशुपाशयङ्कर्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं अमृतादिमहाशक्तिसंवृताय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं दातीश्वर्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं अनाथादिनिलयाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं श्यामाभाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं वदनत्रयाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं दंष्ट्रोज्ज्वलाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं अक्षमालाधराय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं रुधिरसंस्थिताय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कालरात्यादिशक्तोपवृताय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं स्निग्धोदरप्रियाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं महावीरेन्द्रवरदाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं काकिन्यम्बास्वरूपिण्यै नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं मणिपुराब्जनिलयाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं वदनत्रयसंयुताय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं वज्राधिकाय गोपेताय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं कामर्यादिनिरावृताय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं रक्तवर्णाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं मांसनिष्ठाय नमः। पुष्पं समर्पयामि। ॐ ऐं ह्रीं श्रीं गुणानन्दप्रीतमानसाय नमः। पुष्पं समर्पयामि। यहाँ पर वस्तु परिपूर्ण हुआ है, आधा परिपूर्ण हुआ है। बड़ी दुर्गा मैया की। ऐं ह्रीं श्रीं समस्तभक्तसुखदायै नमः। पुष्पं समर्पयामि। भैया माइक जरा तेज करें। ओम।